ऐं श्रीं क्लीं ऐं अरं बं मं हं हं सं सं तं तं पं पं बं बं हं हं शं सं तं तं पं पं झं झं छीं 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 द्रां द्रां द्रीं द्रीं द्राव द्राव। नमो हरते भगवते श्रीमते पवित्र जलेन जिनबिन सिंचामि स्वाहा। तीर्थोत्तम नीरे क्षीरवार्धि रूप के स्नापयामि जनता तांजनान सर्वार्थ सिद्धिदान। ओम ह्रीं श्री विश्वादेवी जल स्नांति स्वाहा। ओम ह्रीं श्री विश्वादेवी जल स्नांति स्वाहा। श्री जी का अभिषेक करें हमने के शुद्ध जल द्वारा, धुल जाए पाप हमारा। श्री जी अनंत गुण वाले हैं, ये परम शुद्ध तन वाले हैं, इनके चरणों में वंदन कर सतवारा, फिर करें शुद्ध जल धारा। जय बोले खजरसी आदिनाथ भगवान की जय, बोले चंदा भगवान की जय, बोले शांतिनाथ भगवान की जय। प्रतिदिन शांति धारा करता परिवार श्रीमान सेठ प्रमोद जी, श्रीमती सविता जी, पुत्री डॉक्टर प्रीति जी, छाया पुत्र श्री अंकुर, श्रीमती अंकिता जी, श्री अंकुर जी, श्रीमती मिसेल जी, समस्त कोयला परिवार बिलासपुर। एवं आज की शांति धारा करता श्री विनय जी, रेखा जी, विभोर जी, गरिमा, दिव्य, आसवी, श्रीमती समता, अजित, सोनल, प्रियंक, प्रांजल, राहुल, मारिया, विहान, श्री सुरेंद्र जी, शोभा जी, सुमित, हर्षिता, संकेत, श्री अनिल जी, साधना जी, सौरभ जी, मानसी जी, गौरव, साक्षी, संयम, अक्षत, सा परिवार भोपाल। एवं श्रीमती करुणा, दिनेश, श्वेता, दीपेश जी, दीपाली, आयुष जी, भव्यम, अनिहा, हितम, एकांश, तारांश के स्वास्थ्य लाभ हेतु, गर्भस्थ शिशु संस्कार हेतु, गंज बासौदा, पार टेंट हाउस। एवं श्रीमान कमलेश जी जैन, अल्पना, अनिमेश जैन, सा परिवार बिलासपुर। जय श्री ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। ओम नवो अरिहंताणं नवो सिद्धाणं नवो आर्याणं नवो झाणं नवो शब्शाहुणं चित्तारि मंगलम अरिहंता मंगलम सिद्धा मंगलम शाह मंगलम केवली प्रतोधम्म मंगलम। चित्तारि लोत्मा अरिहंता लोत्मा सिद्धा लोत्मा शाहु लोत्मा केवली प्रतोधम्म लोत्मा। चित्तावली शरणं पब्बजामि, अरिहंते शरणं पब्बजामि, सिद्धे शरणं पब्बजामि, शाहु शरणं पब्बजामि, केवली प्रतोधम्म शरणं पब्बजामि। श्री वीतरागाय नमः। ओम नमो रते भगवते श्रीमती पार्थितंकराय द्वादश गण प्रविष्टाय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयं सिद्धाय बुद्धाय परमात्माने परम सुखाय ताई लोकमाय व्याप्तन संसार चिकमदनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत वीराय सुखाय सिद्धाय बुद्धाय तिलुक वंशकराय सप्त ज्ञानाय सप्तनामने धरणेन फड़ा मंडल मंटाय ऋषि आरिका श्राप साप कर चतुक संगो सर्वनाशनाय घाति गर्नाशनाय घाति गर्नाशनाय अब्बादम छिन्न छिंदे विन्दे मृत्युम छिन्न छिंदे विन्दे अतिकामम छिन्न छिंदे विन्दे रतिकामम छिन्न छिंदे विन्दे क्रोधम छिन्न छिंदे विन्दे अग्निम छिन्न छिंदे विन्दे सर्वशत्रुभयं छिन्न छिंदे विन्दे सर्वोपसर्गं छिन्न छिंदे विन्दे सर्वविघ्नं छिन्न छिंदे विन्दे सर्वभयं छिन्न छिंदे विन्दे सर्वराजभयं छिन्न छिंदे विन्दे सर्वचोरभयं छिन्न छिंदे विन्दे सर्वदुष्टभयं छिन्न छिंदे विन्दे सर्वमृगभयं छिन्न छिंदे विन्दे सर्वात्मचक्रभयं छिन्न छिंदे विन्दे सर्वपरमन्त्रं छिन्न छिंदे विन्दे सर्वशूलरोगं छिन्न छिंदे विन्दे सर्वक्षयरोगं छिन्न छिंदे विन्दे सर्वकुष्ठरोगं छिन्न छिंदे विन्दे सर्वक्रूररोगं छिन्न छिंदे विन्दे सर्वनरमारिं छिन्न छिंदे विन्दे सर्वगजमारिं छिन्न छिंदे विन्दे सर्वस्यमारिं छिन्न छिंदे विन्दे सर्वगोमारिं छिन्न छिंदे विन्दे सर्वमहिष्मारिं छिन्न छिंदे विन्दे सर्वधान्यमारिं छिन्न छिंदे विन्दे सर्ववृक्षमारिं छिन्न छिंदे विन्दे सर्वगुल्मारिं छिन्न छिंदे विन्दे सर्वपत्रमारिं छिन्न छिंदे विन्दे सर्वपुष्पमारिं छिन्न छिंदे विन्दे सर्वफलमारिं छिन्न छिंदे विन्दे सर्वराष्ट्रमारिं छिन्न छिंदे विन्दे सर्वदेशमारिं छिन्न छिंदे विन्दे सर्वविषमारिं छिन्न छिंदे विन्दे सर्वेताल चाकनी भयानी छिन्न छिंदे विन्दे सर्वेदनियम छिन्न छिंदे विन्दे सर्वमोहनियम छिन्न छिंदे विन्दे सर्वकर्माष्टकम छिन्न छिंदे विन्दे। ओम सुदर्शन महाराज मम चक्र विक्रम तेजबल सौरि वीर शांतिम कुरु कुरु सर्वजनानंदनम कुरु कुरु सर्वभव्यानंदनम कुरु कुरु सर्वगोकुलानंदनम कुरु कुरु सर्वग्राम नगर खेट करोट मट्टम पत्तनम सर्वानंदनम कुरु कुरु सर्वलोकानंदनम कुरु कुरु सर्वदेशानंदनम कुरु कुरु। सर्वे यजमानन्दनं कुरु कुरु सर्वं दुःखमानन्दाय पचपट कुट शीघ्रं शीघ्रं यत् सुखं त्रिषु लोकेषु व्याधिवसन्वर्धं हवें क्षेम आरोग्यं स्वस्तिरस्तु विधेते। श्री शांतिरस्तु सदास्तु सोमस्तु सदास्तु जयवस्तु सदास्तु नित्यमारोगस्तु सदास्तु। अस्माकं स्थान धारा करने वाले आचार्य श्री गुरु आचार्य जी महाराज जी, आचार्य श्री 108 समय सागर जी महाराज एवं समस्त मुनि संघ, समस्त आचार्य संघ, समस्त आर्यिका संघ के स्वास्थ्य लाभ हेतु, मुनि श्री प्रयोग सागर जी महाराज जी के स्वास्थ्य लाभ हेतु एवं पूज्य सागर जी अतुल सागर जी के स्वास्थ्य लाभ हेतु एवं प्रतिदिन शांत धारा करता परिवार श्रीमान सेठ प्रमोद जी, श्रीमती सविता जी, पुत्री डॉक्टर प्रीति छाया जी, श्री पुत्र श्री अंकुर जी, श्रीमती अंकिता जी, श्री अंकुर जी, श्रीमती मिसेल जी, समस्त कोयला परिवार बिलासपुर एवं आज के शांत धारा श्री विनय जी, रेखा जी, विभोर जी, गरिमा दिव्य आसवी, श्रीमती समता अजित, सोनल, प्रियंक, प्रांजल, राहुल, मारे अभियान, श्री सुरेंद्र जी, शोभा जी, सुमित, हर्षिता, संकेत, श्री अनिल जी, साधना जी, सौरभ, मानसी, गौरव, साक्षी, संयम, अक्षता परिवार भोपाल एवं श्रीमती करुणा, दिनेश, श्वेता, दीपेश जी, दीपाली, आयुष जी, भव्यम, अनिहा, हितम, एकांश, तारांश के स्वास्थ्य लाभ हेतु, गर्भस्थ शिशु के संस्कार हेतु पारस टेंट हाउस गंजबासौदा एवं श्रीमान कमलेश जी जैन, अल्पना, अनिमेश शाह परिवार बिलासपुर एवं कल्पना जैन, सुहानी जैन के स्वास्थ्य लाभ हेतु, सचना जैन के स्वास्थ्य लाभ हेतु एवं संस्थान द्वारा करने वाले, देखने वाले, सुनने वाले सर्व परिवार सब समाज से एवं समस्त अमरकंटक समाज से पुष्टिरस्तु सदास्तु। संपूजिकानां प्रतिपालिकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र। त्रयं तौ विभाति शशाङ्के कान्ते मुचे स्थितं स्थितिवानुकर प्रतापं मुक्ताफलप्रकरिजालिविवृद्धशोभं प्रख्यापयत्रिजगतः परमेश्वरतम्। ॐ यश स्थापयामि करोमि। उदात्त चल चामर चारु शोभं विभ्राजते तव वपु कलधौते कान्तं उद्यच्च साङ्ख्य शुचि निर्झर वारिधारे मुचेस्तटं सुरगिरिर्विसाते गौमम्। ॐ यश प्रातः चतुष्षष्टि चामर स्थापयामि करोमि। विद्या सागर जी के चरणों में हम झुका रहे अपना माता, जिनके जीवन की हर चर्या बन पड़े स्वयं ही नवगाता। जय नागम का वह सुधा कलश जो बिखराते हैं गले गले, जिनके दर्शन को पा करके खिलते मुरझाए हृदय कल। भावों के निर्मल सरिता में अवगाहन करने आया हूँ, सबका सारा दुख दर्द हरो यह अर्घ भेंटने लाया हूँ। हे तपो मूर्ति हे आराधन हे योगेश्वर हे महासन, यह भक्त कामना देख सके युग युग तक आगामी वत। हम परम पूजाचार्य स्वाट विद्यासागर जी नंदन प्राप्त हरगम निपामते स्वम। जयवंत रहो इस धरती पर, हम भक्तों का उद्धार करो। आचार्य समय सागर गुरु वसुदेव अर्घ स्वीकार कर। ओम परम पूजाचार्य 108 समय सागर जी महाराज जी सत्संग साक्षात खुजराह विराजमान, जो भी आचार्य जो विराज जहाँ विराजमान तुम सबके चरणारविंदों मेरा मन वचन काय से जल फलादि अर्घम निपामते स्वाहा।